द्रभामिनो वधेर्हविमन्दः शतन्त्वा हवामहे चिद्रूपिणी महामाये दिव्यतेजा संकृते तिष्ठदेवी शिखावद्धे तेजो वृद्धिं कुरुष्व मे हरि ओं भद्रं कर्णेभिः देवाः भद्रं पश्येमाक्षभिर्जयत्राः स्थिरैरङ्गैस्तुष्टवागुंसस्तनोर्भिर्वसेमहि देवहितं जदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् अवदक्षिणातात्